रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः नवमः पाठः क्रीड़ा स्पर्धा हुमा यूयं कुत्र गच्छथ इंदरः वयं विद्यालयं गच्छामः तत्र क्रीड़ा स्पर्धाः सन्ति वयं खेलिष्यामः रामचरणः किं स्पर्धाः केवलं बालकेभ्यः एव सन्ति प्रसन्ना नहीं बालिकाः अपि खेलिष्यन्ति रामचरणः किं यूयं सर्वे एकस्मिन् दले अस्था अथवा पृथक् पृथक् दले प्रसन्ना तत्र बालिकाः बालकाः च मिलित्वा खेलिष्यन्ति फेकना आम बैडमिंटन क्रीडायां मम सहभागिनी जूली अस्ति प्रसन्न एतत् अतिरिक्तं कबड्डी युद्धं क्रिकेटं पादकन्दुकं हस्तकन्दुकं चतुरंगः इत्यादयः स्पर्धाः भविष्यन्ति इंदरः हुमे किं त्वं न क्रीडसि तव भगिनी तु मम पक्षे क्रीडति हुमा नहीं मह्यं चलचित्रं रोचते परं अत्र अहं दर्शकरूपेण स्थास्यामि फेकना अहो पूर्णः कुत्र अस्ति किं सः कस्यामपि स्पर्धायां प्रतिभागी नास्ति रामचरणः सः द्रष्टुं न शक्नोति तस्मै अस्माकं विद्यालये पठनाय तु विशेष व्यवस्था वर्तते परं क्रीडायै प्रबन्धः नास्ति अयं कथमपि न न्यायसंगतः पूर्णः सक्षमः परं प्रबन्धस्य अभावात् क्रीडितुं न शक्नोति इन्द्रः अस्माकं तादृशानि अनेकानि मित्राणि सन्ति वस्तुतः तानि अन्यथा समर्थानि फेकना अतः वयं सर्वे प्राचार्यं मिलामः तं कथयामः शीघ्रमेव तेषां कृते व्यवस्था भविष्यति शब्दार्थः स्पर्धाः प्रतियोगिताएं यूयं तुम सब वयं हम सब खेलिष्यामः खेलेंगे मिलित्वा मिलकर नियुद्धं जुड़ो पादकंदुकं फुटबॉल हस्तकंदुकं वॉलीबॉल चतुरंगः चेस चलचित्रं सिनेमा स्थास्यामि रहूंगी रहूंगा द्रष्टुं देखने के लिए न्यायसंगतः उचित तादृशानि वैसे अन्यथा समर्थानि भिन्न तरीके से योग्य अभ्यासः उच्चारणं कुरुत अहम् आवाम वयम् माम आवाम अस्मान् मम आवयोः अस्माकम् त्वं युवाम यूयम् त्वां युवाम युष्मान् तव युवयोः युष्माकम्